सान्द्रानन्दपयोद सौभगतनुं पीताम्बरं सुन्दरं पाणौ बाणसरासनं कटिलसत्तूणीरभारम्बरं राजीवायतलोचनं धृतजटा जूटेन संशोभितं सीता लक्ष्मण संयुतं पथिगतं रामाभिरामं भजे। नमस्काराः। ओंकार दूरदर्शनस्य तावत् मम प्रियाः प्रेक्षकाः, भवतां समेषाम् अस्माकं संस्कृतम् इति कार्यक्रमस्य अद्यतन श्रृंखलायां हार्दं स्वागतम् अभिव्यनज्मि। अहं तावत् भवताम् आकाशनीलं गोविन्दः। अस्माकं संस्कृतम् इति कार्यक्रमे विशिष्य संस्कृतम् आश्रित्य नानाविधानां शास्त्राणां विज्ञैः सह संवादः प्रायः भवति। कदाचित् विशिष्टं पर्व सन्निहितं वर्तते चेत् भूमिकारूपेण तद्विषयेपि निगद्य अनन्तरं संवादः प्रवर्तते। अद्य मया साकं संवादाय ओंकार दूरदर्शनस्य अस्मिन् कक्षे उपस्थितो विद्यते संस्कृतस्य महान् विद्वान् प्राध्यापक डॉक्टर पदवीकः भागवत प्रसाद शर्मा महोदयः। असौ नेपाल संस्कृत विश्वविद्यालयस्य शिक्षाध्यक्षचरः वर्तते। प्राचार्यादिषु पदेषु अपि स्थित्वा संस्कृतस्य सेवाम् असौ कृतवान् अस्ति। संस्कृत साहित्यस्य बहुकालं प्राध्यापनं विहितवान् असौ प्राध्यापक डॉक्टर भागवत प्रसाद शर्मा महाभागः अस्ति। संस्कृतस्य गूढपर्यन्तं गच्छति, प्राशासनिकोऽपि अनुभवो महान् विद्यते अस्य। अतः महान्तं प्रमोदम् अनुभवम् अद्यतन कार्यक्रमस्य संवादम् अहम् आरभे। सर्वादौ अद्यतन मे अतिथेः भागवत शर्मणः महोदयस्य हार्दं स्वागतं करोमि। महोदय, ओंकार दूरदर्शने अस्माकं संस्कृतम् इति कार्यक्रमे भवतः हार्दं स्वागतं करोमि। धन्यवादान् व्याहरामि भवते। कथम् अस्ति भवान्? समीचीन एव अस्मि। प्रथमं तावत् प्रष्टुम् इच्छामि, भवांस्तु शास्त्राणाम् एव विज्ञः नास्ति। तत्रैव पाठवं केवलं शास्त्रेषु एव न, प्रशासनस्यापि किञ्चन भवतः योगदानम् अस्ति। कश्चन महान् अनुभवोऽपि विद्यते। भवान् शिक्षाध्यक्षरूपेण अपि संस्कृत विश्वविद्यालयस्य नेतृत्वम् ऊढवान् अस्ति। मूलतः संस्कृतशिक्षायाः अस्मद्देशे का समस्या वर्तते? संस्कृतशिक्षां प्रति किमर्थं तावत् आकर्षणं नास्ति यावत् अस्माभिः इष्यते? संस्कृतशिक्षायाम् आकर्षणं यावत् अपेक्षितं वर्तते तावत् संस्कृतशिक्षायाः तावान् प्रसारो नास्ति। जनाः संस्कृतस्य महत्त्वं न विदन्ति। संस्कृतज्ञाः अपि प्रायः उपेक्षाभावेनैव व्यवहारं विदधति। तेन कारणेन संस्कृतस्य तथा समीचीना स्थितिः नास्ति यथा आवश्यकी वर्तते। एवं भवान् शिक्षाध्यक्षः अपि भूतः तदा तु भवता तस्य गूढपर्यन्तं गत्वा समस्यायाः केन्द्रं किं वर्तते, तस्य समस्यायाः तादृश्याः समस्यायाः परिहारोपायाः के भवितुम् अर्हन्ति इत्यपि भवान् प्रायः जानीयात्। स्वानुभवान् कृपया अस्मद्दर्शकान् वदतु। अत्र एका स्थितिः विश्वविद्यालयस्य वर्तते। विश्वविद्यालयस्य स्थितिविषये सम्प्रति तु महती समस्या वर्तते। यत् उत्तरमध्यमकक्षा विश्वविद्यालयात् निस्सारिता। तदनन्तरं तत्र माध्यमिकशिक्षापरिषदा यावन्तः विद्यार्थिनः उत्पाद्य आसन् तावन्तः विद्यार्थिनः न उत्पाद्यन्ते। अत एव छात्राणाम् अभावः एव अधिकतया समस्यारूपेण तत्र परिवर्ति। तदनु व्यवस्थापनस्य समस्या अपि वर्तते, आर्थिकी समस्या अपि वर्तते, बहुया समस्या वर्तन्ते। येन संस्कृत विश्वविद्यालयस्य स्थितिः तत् अपेक्षानुसारेण अग्रे न चलति। तदनन्तरं विद्यार्थिनां बाहुल्यस्य अभावादपि प्राध्यापकानां, कर्मचारिणां, व्यवस्थापकानां च अनुत्साहः वरीवर्ति। तेन संस्कृतस्य स्थितिः अधिका समीचीना नास्ति। यादृशी स्थितिः सम्प्रति अस्माभिः अपेक्ष्यते। एवं न तत्र भवान् यदा शिक्षाध्यक्षरूपेण आसीत्, उपकुलपतिरपि भवत् सखा आसीत्, एवं
तत्र इतर विश्वविद्यालयानाम् अपेक्षया यथा त्रिभुवन विश्वविद्यालयो विद्यते, अन्येपि विश्वविद्यालयाः सन्ति, सर्वकारपक्षतः संस्कृत विश्वविद्यालयं प्रति कीदृशी दृष्टिः उपस्थापिता वर्तते? समाना वर्तते उताहो अस्ति किञ्चन वैषम्यम्? कथने तु सर्वे कथयन्ति संस्कृत विश्वविद्यालयस्य संस्कृतशिक्षाया कृते च अस्माभिः समीचीनतया गभीरतया च विचार्यते, तस्य हितम् संस्कृतस्य हितम् अपेक्ष्यते, संस्कृतस्य प्रचारः अधिकः भवतु इति कथयन्ति। परन्तु व्यवहारतः सर्वकारस्यैव तादृशी स्पष्टा नीतिः नास्ति येन संस्कृतस्य समुचितः विकासः स्यात्। एवं वक्तुं वयं शक्नुमः सर्वकारस्य तत्र दृष्ट्यामपि काचित् समस्या विद्यते, यावत् उदात्ततया चिन्तनीयं सर्वकारपक्षतः चिन्तितं नास्ति। अस्माकम् आयासाः अपि अल्पाः जाताः वा? अस्माकम् आयासेषु अपि अल्पत्वं विद्यते। यथा अपेक्षितं भवति यादृश्या साधनाया अपेक्षा संस्कृतविदुषां कृते वर्तते, संस्कृतविद्वद्भिरपि तादृशी साधना मनसा न विधीयते। अपरञ्च विद्यार्थिनामपि रुचिर्विघटमाना अस्ति। रुचिर्विघटने कारणं वर्तते वृत्तेरभावः। तत्र समुचिता वृत्तिः यदि संस्कृतस्नातकैः समुपलभ्येत तदा समीचीनतया तत्र छात्राणाम् आकर्षणं सम्भवति स्म। प्रायः अवलोक्यते लोकसेवा आयोगस्य प्रतियोगितासु अपि समान अवसरो नास्ति। यदि संस्कृतस्नातकानामपि मानविकीशास्त्रस्नातकानामिव समानः अवसरः कल्प्येत, यदि माध्यमिकशिक्षा परिषदा उच्चमाध्यमिकशिक्षां यावत् संस्कृतशिक्षाया अनिवार्यत्वं विधीयेत, आवासीयेषु विद्यालयेषु अपि संस्कृतस्य सम्यक्तया पठनं पाठनं परिचाल्यते, तदा संस्कृतस्य कृते काचन भूमिका निर्मिता भवितुं शक्नोति स्म। परन्तु तादृशी स्थितिः अधुना नास्ति। माध्यमिकशिक्षा परिषदा अपि संस्कृतोच्चमाध्यमिकविद्यालयेषु तथा आधिक्येन विद्यार्थिनाम् अध्ययनस्य अवसरः न कल्पितः, तेन च किञ्चित् काठिन्यं वर्तते। अपरं गुरुकुलादिभिः कश्चन प्रयासः विधीयते। गुरुकुलेषु अपि प्रयासे सञ्जायमानेपि तत्र समस्याः सन्ति। आर्थिकी समस्या वर्तते, व्यवस्थापनस्य समस्या वर्तते। बहुषु समस्यासु विद्यमानासु गुरुकुलैरपि समीचीनतया केषुचित् गुरुकुलेषु समीचीनतया अध्ययनं भवति। यथा विश्वविद्यालयस्य आङ्गिकविद्यापीठापेक्षया अपि तत्र समीचीनतया अध्ययनम् अध्यापनं च प्रचलति, परन्तु तत् पर्याप्तं नास्ति। अत एव संस्कृतशिक्षाया प्रसाराय प्रचाराय अधिकाय लाभाय च तेन अधिकं लाभं ग्रहीतुं शक्यते यदि आधारभूमिः संस्कृतशिक्षायै समीचीनतया निर्मीयते। एवं मम प्रिय वीक्षकाः, अद्य अहं नेपाल संस्कृत विश्वविद्यालयस्य शिक्षा अध्यक्षचरेण प्राध्यापक डाक्टर पदवीकेन भागवत प्रसाद शर्मणा महाशयेन सह संवादं कुर्वन् अस्मि। तावत् भवता संवादकाले महान् विषयः एकः उपस्थापितः। अस्माकं विद्यार्थिनां संख्यापि दिनदिनशः क्षीयमाणा वर्तते संस्कृतशिक्षानिमित्तं। यद्यपि संस्कृतं प्रति आकर्षणं प्रवृद्धं भवेत्, एवञ्च प्रायशः भवता एकः विषयः इदानीं प्रोक्तो वर्तते, माध्यमिकशिक्षापर्यन्तं संस्कृतम् अनिवार्यं भवेत् इति। प्रथमकक्षातः आरभ्य तन्नाम 12 कक्षां यावत् संस्कृतम् अनिवार्यविषयरूपेण यदि पाठ्यक्रमे सन्निविष्टं स्यात् तथा सति तत्र विश्वविद्यालयस्य छात्राणामपि तत्र उपस्थित्यै तत्र संख्यादृष्ट्यापि महान् लाभः भविष्यति इति। यदा पर्यन्तं जनशक्तिर्निर्मिता न भवति तदा पर्यन्तं तु अध्यापनस्य व्यवस्थायापि किमपि न भवति। यदि बहवः अध्येतारः तत्र प्रविशन्ति तैः
स्वस्वरुच्यानुसारेण विषया गृह्यन्ते अध्ययनं विधीयते तदैव समीचीनतया अध्ययनस्य व्यवस्था सम्भवति। सर्वतः विश्वविद्यालय संस्कृत विश्वविद्यालय अन्येषु च संस्कृत शिक्षणालयेषु विद्यालय माध्यमिक विद्यालयेषु गुरुकुलेषु च एषैव प्रथमा समस्या विद्यते यत् तत्र छात्राणां प्रवेशो न्यूनतया जायते। येन किं भवति व्यवस्थापने अपि अनुत्साह एव सञ्जायते। तेन किञ्चित् काठिन्यं वरीवर्ति। यदि सम्यक्तया उच्चमाध्यमिकशिक्षां यावत् 12कक्षां यावत् अनिवार्यतया संस्कृतस्य अध्ययनं भवति तदा जनानां संस्कृताध्ययनस्य आधारः अपि समीचीनतया निर्मितः भवति। तदनन्तरम् उच्चशिक्षायै विद्यार्थिनः अपि पर्याप्तरूपेण गन्तुं शक्नुवन्ति। अपरञ्च आत्मनः परिचयविषये एतदेव उच्यते आत्मानं न स जानाति यो न जानाति संस्कृतं। ये जना संस्कृतं न विदन्ति नेपालस्था भारतीया वा जना ते आत्मानमपि न विदन्ति। आत्मज्ञानाय आत्मपूर्वजज्ञानाय आत्मसंस्कृतिज्ञानाय आत्मधर्मज्ञानाय संस्कृतं नैपालकानां कृते अपरिहार्यमेव वर्तते। यदा अत्र तिष्ठन्ति जना अत्र तु प्रायः दुष्प्रचारोऽपि वर्तते। संस्कृतं ब्राह्मणभाषा वर्तते, संस्कृतं पौरोहित्यविद्या वर्तते, तदतिरिक्तं संस्कृते किमपि नास्ति। एतादृशेन प्रचारेणापि जनानां तत्र अरुचिर्भवति। परन्तु यदा ते एव जना अत्र दुष्प्रचारं कुर्वन्ति यदा विदेशेषु गच्छन्ति तत्र संस्कृतस्य महत्त्वं दृष्ट्वा अत्र आगत्य अस्माभिः संस्कृतं नाधीतं सा एव महती अस्माकं त्रुटिः जाता। अधुना वृद्धत्वेपि संस्कृतं पठितुं वाञ्छामि इति कथयन्तः जनाः श्रूयन्ते। तेन किं भवति अस्माकं प्रचारः प्रसारः जनेभ्यः संस्कृतस्य महत्त्वबोधाय निश्चिताः कार्यक्रमाः विधेयाः भवन्ति। ये अत्र न सञ्चाल्यन्ते। तेन अपि जनानाम् अरुचिः वर्धमाना वर्तते। एवं बहु सम्यक्। प्रायः अस्माकम् एतस्य कार्यक्रमस्य एकं लक्ष्यं वर्तते संस्कृतं शास्त्रेषु एव न विराजतां, संस्कृतं जनभाषारूपेणापि तत्र प्रतिष्ठापितं भवेत्। अतः भाषाविषये विश्वविद्यालयस्य तावत् ध्यानं नैव गतं वा। केचन इत्थं तर्कयन्ति विषयवस्तुनः ज्ञानं सुमहत् भवति, भाषाज्ञानं तावत् प्रमुखं नास्ति इति। केचन न भाषामाध्यमेनैव विषयवस्तुनः बोधः सुकरः इति चिन्तयन्ति। विषयेऽस्मिन् भवान् किं वक्ति? भाषायाः क्षेत्रे तत्र जनभाषात्वं विचिन्त्य संस्कृतेन न कोऽपि कार्यक्रमः अग्रे सारितो वा? तादृश कश्चन अनौपचारिकः कार्यक्रमस्तु नास्ति। औपचारिकरूपेण तत्र विद्यार्थिनाम् अध्ययनस्य व्यवस्था तु समीचीना एव वर्तते। तथापि किं भवति मया संस्कृतं भाषात्वेन व्यावहारिकभाषात्वेन प्रतिष्ठितं भवतु इत्यस्मिन् विषये असम्भवं तु किमपि नास्ति। एतस्मिन् विषये मया अधुना एकः प्राध्यापक हरिप्रसाद शर्मा आचार्यः स्मर्यते एतस्मिन् विषये। तस्मिन् विषये किमपि कथयामि अपि अत्र। यदा मम विश्वविद्यालये प्रवेशः सञ्जातः तदा अहं कनीयान् प्राध्यापकः आसं। तत्र तस्य विषये बहु श्रुतम्। अत एव अहम् एकदा तस्य गृहं गतः तं मिलितुं। स तत्रैव प्राध्यापकः आसीत्। मया दृष्टं यत् तस्य गृहे ये बालकाः आसन् सर्वेपि संस्कृतं वदन्ति स्म, विदन्ति स्म। कथितमपि सम्यक्तया विदन्ति स्म, आत्मनापि संस्कृतं सम्यक्तया वदन्ति स्म बालाः। तदनन्तरं तस्य पत्न्या सह मिलितः तया कदाचिदपि औपचारिकी शिक्षा गृहीता नासीत्। एकस्यां कक्षायामपि प्रथमकक्षायामपि तेन अध्ययनं विहितं नासीत्। परन्तु सा सम्यक्तया संस्कृतं वदति स्म। अस्माभिः कथितं सर्वं सम्यक्तया जानाति स्म, वेत्ति स्म।
तस्य अनक्षरः अक्षराणां परिचयः अपि तस्य नासीत्। तत्र एकः कर्मकरः आसीत् वृद्धः, सोऽपि संस्कृतं वदति स्म, सम्यक्तया जानाति स्म। तदनु तेन कथितं गोष्ठे गच्छामः। तस्य गोष्ठे अहं तेन सह गतवान्। तत्र गावः स्थिताः आसन्। तेन गावः उत्थातुम् अनुरुद्धः संस्कृतभाषायां। गावः अहम् अत्र आयात अस्मि, मम अतिथयोऽपि अत्र वर्तन्ते, भवत्यः उत्तिष्ठन्तु। गावः उत्थिता। तदनन्तरं तेन एका गौ मूत्रदानार्थं प्रार्थिता। गवा मूत्रितं। केवलं गाव एव नैव, तदनन्तरं तेन कुक्कुरः आहुता। कुक्कुरः आहुता संस्कृतभाषायां। भो कुक्कुरा अत्र आयान्तु, तारस्वरेण कथितम्, अत्र आयान्तु, मया भवतां कृते भोजनं निर्मितम् अस्ति, भोक्तुम् आगच्छन्तु। वारं वारं द्वित्रिवारं चतुर्वारं तारस्वरेण उक्तवान्। तदनन्तरं परिवेशे स्थिता, ग्रामे स्थिता द्वित्रा कुक्कुरा तत्र समायाता। तेन ओदनं दत्तं। तदनन्तरं तेन काका आहुता। अरे काकः आहुता। तत्र पञ्चशः काका समायाता। तेन भोजनं दत्तं सपदि एव। पञ्चवारं षड्वारम् आहूतवान्। रे काका आगच्छन्तु, रे काका आगच्छन्तु, मया भोजनं सज्जीकृतम् अस्ति। काका समायाता। तेन तत्र गोधूमान्नं प्रसारितं तेषां कृते, तैः भुक्तम्। एवं असम्भवं नास्ति संस्कृतभाषा व्यावहारिकभाषातया प्रतिष्ठिता भवितुं शक्नोति, परन्तु एतावता अधुना या स्थितिः वर्तते तेन तथा सारल्यं नास्ति। यतोहि प्रतिलक्ष्यम् एकोऽपि जनः संस्कृतं वदति न वा। केवलं नेपालस्य विषये, नेपालस्य परिप्रेक्ष्ये कथ्यते। नेपालस्य स्वत्वं वर्तते संस्कृते। संस्कृतवाङ्मये यत् निहितं वर्तते तद् अस्माकं पूर्वजैः महता प्रयासेन तपस्या विधाय, अनुसन्धानानि विधाय, बहु अनुसन्धाय तत्र स्थापितं वर्तते। सर्वमपि वाङ्मयं यत्र अस्माकं पूर्वजानां स्वत्वं वर्तते, अतएव अस्माकं पूर्वजानां तत् स्थापितम्, अतएव अस्माकम् अपि तत्र समानं स्वत्वं वर्तते। तथापि अत्र प्रतिलक्ष्यम् एकोऽपि जनः, शतस्य वार्ता नास्ति, प्रतिशतं न कथ्यते, प्रतिसहस्रमपि न कथ्यते। प्रतिलक्ष्यम् एकोऽपि जनः संस्कृतं वक्ति न वा। लक्षमितेषु जनेषु अपि संस्कृतस्य एकोऽपि वक्ता न लभ्यते। एकतः। अपरतः प्रसारणेपि कति दूरदर्शनकेन्द्राणि नेपाले सन्ति। सत्यं। कति आकाशवाणी केन्द्राणि सन्ति। तेषु आकाशवाणी केन्द्रेषु केवलं पञ्चफलकानि संस्कृते समाचाराः प्रसार्यन्ते। द्वयो नेपाल टेलिभिजन केन्द्रे, ओंकार दूरदर्शन केन्द्रे च केवलं द्वयो दूरदर्शन केन्द्रयो प्रतिसप्ताहम् एकवारं वारद्वयं वा संस्कृतस्य प्रसारणं भवति। तेन तु संस्कृतभाषायाः प्रसारः समीचीनः वर्तते इति आशा अपि नास्ति। अतः स्थितस्य गतिर्चिन्तनीया। स्थितस्य गतिश्चिन्तनीया। यदि अत्र मया यथा पूर्वमपि कथितं, माध्यमिकशिक्षापरिषदा 12कक्षां यावत् संस्कृतम् अनिवार्यतया प्रतिष्ठाप्यते। संस्कृतस्य अध्ययनम् अनिवार्यं विधीयते। तदनु ये आवासीय विद्यालयाः वर्तन्ते तैः यथा आङ्ग्लभाषायां यत्नो विधीयते तथैव संस्कृतस्य कृतेपि संस्कृतसम्भाषणाय अपि यत्नः विधीयन्ते। तदनु लोकसेवाया प्रतियोगितासु संस्कृतस्नातकैः समानाः अवसराः लभ्यन्ते। तादृश्यां स्थितौ भवादृशा युवानः यदि निरन्तरं प्रयत्नं विदधति तदा पुरा योगस्य प्रचारः कियः नासीत्। एकेन रामदेवेन न केवलं भारते समस्ते विश्वे अपि एकम् आन्दोलनं, यौगिकम् आन्दोलनं संस्थापितं। तेन अधुना तु मन्ये
भूमण्डलेपि भूमण्डले व्याप्तं वर्तते सर्वं। भूमण्डले योगस्य चर्चा व्याप्ता वर्तते, योगं प्रति जनानाम् आकर्षणं वर्तते। तदनु संस्कृत विश्वविद्यालयेन अन्याभिः च संस्कृतसंस्थाभिः यत्र यत्र संस्कृतस्य अध्ययनम् अध्यापनं भवति ताभिः संस्थाभिः सम्यक्तया संस्कृतस्य प्रचाराय प्रसाराय अनुसन्धानाय च व्यवस्था विधीयते। सर्वकारेण शासनीय सञ्चारमाध्यमेषु तदनन्तरं वैयक्तिकरूपेण सञ्चालितेषु च सञ्चारकेन्द्रेषु समीचीनतया संस्कृतस्य प्रचारस्य प्रसारस्य व्यवस्था भवति। तदनु किं भवति, यत्र जनानां ग्रामे ग्रामे स्थाने स्थाने सम्भाषणशिबिराणि आयोज्यन्ते, तत्र संस्कृतस्य महत्त्वेन सहैव संस्कृतभाषाया प्रचारः प्रसारः संस्कृतसम्भाषणे क्षमता उत्पाद्यते। तदनन्तरमेव एतत् कल्पयितुं शक्यते यत् संस्कृतभाषा व्यावहारिकी भाषा भवति इति। अन्यथा तु सारल्यं नास्ति। बहु उत्तमं, भवता सम्यक् प्रत्यपादि विषयः। भवता संवादकाले प्रोक्तं तत्र भारतदेशे तावन्तु विश्वविद्यानिलयाः संस्कृतनिमित्तं प्रतिष्ठापिताः सन्ति। तत्र प्रतिराज्यं प्रायः शिक्षणपरिषदपि वर्तते। यथा उच्चमाध्यमिकशिक्षा परिषत् तत्र उत्तरप्रदेशस्था भवति, उच्चमाध्यमिकसंस्कृतशिक्षा परिषत् उत्तरप्रदेशस्था, एवं रूपेणापि तत्र कल्पना वर्तते। एवञ्च तन्नाम भारते संस्कृतस्य सुमहान् समाजो विद्यते। अस्माभिः तैः सह समन्वयाय चेष्टा विहितापि न प्राप्यते। ते कथङ्कारं पाठ्यक्रमं रचयन्ति, कथङ्कारं बालान् छात्रान् च प्रबोधयन्ति, भाषानिमित्तं ते किं किं कुर्वन्तः सन्ति। केवल भारतदेशे प्रामुख्येन यत् कार्यं सञ्जायमानं वर्तते इतरत्र जर्मनादिषु देशेषु अपि स्यात्, तैः सह समन्वयाय विश्वविद्यालयेन कोऽपि आयासः कृतो न दृश्यते। भवान् किं वक्ति विषयेऽस्मिन्? समन्वयस्य सम्बन्धस्य प्रयासस्तु करणीय एव भवति, प्रयासः कृतोऽपि वर्तते। तत्रत्य व्यवस्थापकाः प्रयासं कुर्वाणाः अपि सन्ति, न केवलं भारते एव परन्तु विदेशेषु अपि अन्येषु भारतात् अतिरिक्तेषु देशेषु अपि सम्बन्धस्य विस्ताराय प्रयत्नः जायमानो वर्तते। तथापि भारते यथा वर्तते बहुषु राज्येषु द्वादशकक्षायां यावत् संस्कृतम् अनिवार्यं वर्तते। प्रायशः बहुषु राज्येषु वर्तते, सर्वेषु तु नास्ति, परन्तु बहुषु राज्येषु संस्कृतम् अनिवार्यं विद्यते। तदनु बहुषु राज्येषु मया तत्र राजस्थाने दृष्टं, तत्र शिक्षान्तरस्य कृते एकः शिक्षामन्त्रालयो वर्तते। संस्कृतशिक्षायाः कृते पृथगेव संस्कृतशिक्षामन्त्रालयो वर्तते। अरे राम, मन्त्रालय एव पृथक् वर्तते। अहं यदा शिक्षाध्यक्षे आसं तदा एकस्मिन् कार्यक्रमे राजस्थानं प्राप्तः। तत्र मया दृष्टः संस्कृतशिक्षामन्त्री वर्तते पृथक्। अन्येषां सर्वेषां विषयाणां कृते विषयान्तराणां कृते एकः मन्त्रालयः शिक्षामन्त्रालयः, परन्तु संस्कृतस्य कृते एकः स्वतन्त्र पृथगेव शिक्षामन्त्रालयः वर्तते, संस्कृतशिक्षामन्त्रालयः। संस्कृतज्ञः एव तत्र मन्त्रिरूपेण कार्यं करोति। परन्तु अत्र तु शिक्षणालयेषु अपि बहुषु शिक्षणालयेषु असंस्कृतज्ञाः कार्यं कुर्वन्ति। तेनापि संस्कृतस्य मर्म तैः सम्यक्तया न ज्ञायते। तदनु तस्य विकासाय कथं यत्नः सम्भवति। तथापि मया एतत् सगर्वं कथ्यते, भारते यादृशः प्रचारः यादृशः प्रसारः संस्कृतस्य वर्तते, नेपाले ततो अधिकमेव वर्तते। तद्दृष्ट्यापि अधुनापि यद्यपि अत्र शासनदृष्ट्या विहिता प्रयासाः न्यूना वर्तन्ते। वैयक्तिकरूपेण जनाः विद्यालयं संस्कृतविद्यालयं न सञ्चालयन्ति। कानिचन गुरुकुलानि वर्तन्ते, परन्तु सर्वाणि तादृशानि न सन्ति। भारते वैयक्तिकरूपेणापि संस्कृते निवेशं जनाः कुर्वन्ति। अत्र तादृशी स्थितिः नास्ति। तथापि संस्कृतस्य स्थितिः यदि सामग्रेण
पर्यालोच्यते तदा भारतस्य अपेक्षया नेपाले नैयून्यं नास्ति, नैयून्यं नास्ति। यदि यथा भारते वर्तते, बहुषु राज्येषु वर्तते, उच्च शिक्षा के अरे उच्च माध्यमिक शिक्षायां यावत् संस्कृतम् अनिवार्यं वर्तते, तथैव नेपालेपि संस्कृतस्य अनिवार्यता विधीयते। तदनु वैयक्तिकै जनैरपि संस्कृते सन्निवेशो विधीयते। स्थाने स्थाने सामूहिकरूपेण जनै संस्कृतशिक्षाया कृते, संस्कृतशिबिराणां कृते, संस्कृतस्य प्रचारस्य कृते यत्नः विधीयन्ते। तदा नेपालः संस्कृतस्य सन्दर्भे जगद्गुरुत्वेन प्रतिष्ठातुं शक्नोति इति मे विश्वासो वर्तते। सम्यक्। अहं किञ्चित् विषयम् अत्र कञ्चन विषयं वदामि। भवता राजस्थाने संस्कृतमन्त्री एव पृथक् अस्ति इति यत् प्रोक्तं, तादृक् एव कश्चन रोमाञ्चकरः विषयः मया श्रुतः आसीत्। कदाचित् भारतदेशस्य संस्कृतपरिषदि संस्कृतात् अतिरिक्तविषयस्य पृथक् विषयस्य इतरविषयकं जनं चितवन्तः तत्रत्य प्रशासकाः। तदनन्तरं तस्यां परिषदि स्थितैः सर्वैरपि त्यागपत्रं प्रदत्तं। संस्कृतस्य नेतृत्वं संस्कृतज्ञः एव कश्चन कर्तुम् अर्हति इति, परन्तु अत्र सा स्थितिः नावलोक्यते। प्रायशः संस्कृतविश्वविद्यानिलयम् एव पश्यामः। कदाचित् नेपाली विषयस्य जनः चितो भवति, कदाचित् अन्यविषयीयजनः चितो भवति। पूर्वं तु आसन् संस्कृतज्ञाः एव गुरवः। इयं दुस्थितिर्न वा? संस्कृतं लेशतोपि न वेत्ति, संस्कृतस्य मर्म कथं वा अभिजानीयात्, कथं वा तस्य नेतृत्वम् उत्तमतया वहेत्? किं वदति भवान्? यद्यपि वैयक्तिकीषु रुचिषु सर्वं निर्भरं भवति। रुचिवन्तः असंस्कृतज्ञाः अपि जनाः संस्कृतस्य विकासाय प्रयतन्ते। अधुनातना असंस्कृतज्ञाः अपि विषयान्तर विज्ञा अपि जनाः यदि प्रतिष्ठिता वर्तन्ते, ते अपि सम्यक्तया एव प्रयतमाना वर्तन्ते संस्कृतस्य विकासाय। अन्ये किं कुर्वन्ति एतदपेक्षया अस्माभिः यदि संस्कृतस्य जनाः एव तत्र प्रतिष्ठिता भवन्तु, संस्कृतस्य मर्म सम्यक् विज्ञाय संस्कृतस्य विकासाय यतन्ताम् इत्यस्मिन् विषये यदि सर्वैः संस्कृतज्ञैः संहत्य कार्यं विधीयते, सर्वकाराय परामर्शो दीयते, तदा कदाचित् समीचीनतया तत् कार्यं पुनः सञ्चालयितुमपि शक्यते। सत्यं। तत्र अस्माकं कालः अल्पः वर्तते, एवं तत्र भवता सह अहं बहुकालं भाषमाणः भवेयम् इति चिन्तयामि, परन्तु अस्माकं निर्धारितः कालः इदानीं किञ्चित् अल्पः वर्तते। अन्तिमे तत्र अस्माकं प्रयत्नादिषु विषयेषु अपि च अस्माकं संस्कृतम् इति ओङ्कारदूरदर्शनस्य वीक्षकान् आदाय, अथ च तत्र मया ये विषयाः त्यक्ताः वा तेषु विषयेषु अस्मत्प्रियदर्शकान् किं वक्तुं भवान् इच्छति? संस्कृतस्य महत्त्वं नेपालस्य कृते अत्यधिकं वर्तते। एवं यद्यपि अधुना वैज्ञानिकाः अपि संस्कृतं प्रति आकर्षिताः सन्ति, यतोहि यथा पूर्वं वैदिके युगे मन्त्रस्य प्राधान्यमासीत्, जनाः मन्त्रेणैव यानानि सञ्चालयन्ति स्म। तादृशे युगेपि संस्कृतस्य प्राधान्यमासीत्। मन्त्राणां साक्षात्कारं विधाय तत्सर्वम् अस्माकं पूर्वजैः संस्कृतभाषायामेव स्थापितं वर्तते। अधुनातने समये जगति यानि यन्त्राणि दृश्यन्ते, यानि यन्त्राणि विद्यन्ते, तेषां कृते अपि संस्कृतः सर्वाधिक उपयोगी वर्तते। संस्कृतभाषायाः सङ्केतान् यन्त्राणि भाषान्तरापेक्षया सहजतया गृह्णन्ति। तादृश्यां स्थितौ अस्माभिः सर्वैः संस्कृतस्य विकासाय, प्रसाराय, प्रचाराय च संहत्य यत्नः विधेयः। तेन अस्माकं कल्याणं भवति, देशस्य कल्याणं भवति, देशस्य कल्याणं भवति, राष्ट्रं प्रतिष्ठितं सम्मानितं भवति। तेन च किं भवति, वयं सुखिनः सम्भवितुं शक्नुमः।
अतएव संस्कृतस्य प्रचाराय प्रसाराय अध्ययनाय च भवन्तः सर्वे प्रार्थ्यन्ते अनुरुध्यन्ते च। अस्तु आचार्यवर्य, भवान् बहुमूल्यवन्तं समयम् अस्माकं कार्यक्रमनिमित्तं दत्तवान् इति कृत्वा दूरदर्शनपक्षतः भवते नैकविधाः धन्यवादाः वितीर्यन्ते। ओङ्कार दूरदर्शनं भवान् च ओङ्कार दूरदर्शनस्य सर्वे जनाः अधिकारिणः सर्वे नमस्यन्ते। येन दूरदर्शनेन अत्र संस्कृतस्य कार्यक्रमस्य सञ्चालनाय साप्ताहिकमपि स्वल्पतरः कालः दत्त प्रार्थ्यते च। यदि ओङ्कार दूरदर्शनं शक्नोति सामर्थ्यं विद्यते तदा दैनिकरूपेण एतादृशान् कार्यक्रमान् सञ्चालयितुं यत्नः दूरदर्शनेन विधेय प्रार्थ्यते, अनुरुध्यते, परामृश्यते च। अस्तु, भक्षितेऽपि लसुने न शान्तो व्याधिरिव तत्र भवता साकं कृते सत्यपि संवादे तत्र मम संवादस्य त्वरा तत्र कामना वा पूर्णा नास्ति। आगामिषु दिवसेषु अपि मया आहूतः सन् भवान् पुनश्च आगमिष्यति इति मे दृढीयान् प्रत्ययो विद्यते। यदि आहूयते तर्हि अवश्यमेव आगच्छामि। नमस्कारः। अस्माकं प्रियवीक्षकाः, अत्यन्तं सुखदः संवादः अभूत्। गुरुवरेण प्राध्यापक डाक्टर पदवीकेन भागवतप्रसाद शर्मणा महाभागेन सह शिक्षाध्यक्षचरो विद्यते नेपाल संस्कृत विश्वविद्यालयस्य। अस्तु, भवन्तः अस्माकं कार्यक्रमं प्रतिवारं पश्यन्तु, दृष्ट्वा च अत्रत्यं न्यून्यम् अपाकर्तुम् अस्मान् संसूचयन्तु च। एतावत् प्रोच्य शिवरात्रिश्च सन्निहिता वर्तते, तदर्थं च अस्माकं कृते भगवान् भूतभावनः श्रीशङ्करः कल्याणं कुर्यात् इति च सर्वान् ब्रुवाणः। तत्र शङ्करं च नमस्कृत्य अद्यतनकार्यक्रमम् अहं पूर्णतां प्रति नयामि, कार्यक्रमात् विरन्तुम् इच्छामि। नमस्काराः। जयतु संस्कृतं, जयतु नेपालदेशः। धन्यवादः।